नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 39तमं दिनम्. Okay, we will start with the answer review. Those who already attempted and want to review it now, you can stay on the call and review it. Or if you want to take this later, you want to attempt this exam later offline, or if you are watching online on YouTube and you are taking the exam offline, please write the exam and then you watch this particular recording. अस्तु, उत्तराणि पश्यामः. तत्र प्रथमः प्रश्नः, गो प्लस् आसनम् अत्र सन्धिं कुरुत इत्यत्र गवासनम् इति रूपम्. अत्र किमर्थम् एतत् उक्तम् चेत् यत्र ह्रस्वः अकारः भवति तत्र प्रकृतिभावः भवति. सर्वत्र विभाषा गोः इत्यनेन. तथा यत्र गो शब्दः भवति अन्यत्र यत्र अकारः न भवति अथवा यत्र अकारः भवति यत्र अच्वर्णः गो शब्दात् परं भवति तत्र अवङ् स्फोटायनस्य इत्यनेन तत्र अवङ् इत्यपि आदेशः तत्र भवति. यदि अवङ् आदेशः न भवति तर्हि प्रकृतिभावस्य अभावे तदानीं यचो यवायवः इत्यनेन तत्र अवादेशः भवति. अतः रूपद्वयम् अथवा प्रक्रियाद्वयं भवितुम् अर्हति. एकत्र औ इति आदेशः भवति, अन्यत्र अवङ् इति आगमः भवति, अवङ् आदेशः भवति. अत्र उभयत्र अपि गवासनम् इति एकमेव रूपम्. यद्यपि तत्र प्रक्रिया द्विधा भवति तथापि तत्र एकमेव रूपं गवासनमिति. परन्तु एतत् सर्वं भवद्भिः चिन्तनीयमासीत् प्रश्न उत्तरसमये. अनन्तरं गो प्लस् आसनम् इत्यत्र अवङ्गादेशः भवति वा? आम् भवति, विकल्पेन भवति. अवङ्गादेशे कृते तथा अकृते च गवासनम् इति एकमेव रूपम्. अतः विकल्पेन भवति, विकल्पेन भवति इत्यनेन तत्र रूपं न भिद्यते, अतः एकमेव रूपं. तृतीयः प्रश्नः, इन्द्रे च इत्येतत् नित्यसूत्रम् आम् उत न? आम्, एतत्तु नित्यं भवति. यतः तत्र इन्द्रशब्दस्य कृते गवेन्द्रशब्दसिद्ध्यर्थम् एतत् सूत्रम् अस्ति. अत्र एकमेव शब्दः अत्र सिद्ध्यति, अतः एतत् सूत्रं नित्यसूत्रमस्ति. चतुर्थः प्रश्नः, प्रगृह्य संज्ञाविधायकानि सूत्राणि लिखत. पञ्चसूत्राणि सन्ति. ईरुदेतिवचनं प्रगृह्यम् इत्यस्मात् आरभ्य पञ्चसूत्राणि सन्ति. तानि सर्वाणि स्मर्तव्यानि एव, अतः अहं पृष्टवान्. पञ्चमः प्रश्नः, रामः गच्छति. अत्र प्लुतविधानं कथं भवति? अत्र कुत्र कस्य वर्णस्य प्लुतः भवति इति प्रश्नः. अत्र प्लुतविधानं न भवति, यतः तत्र सम्बोधनारूपं नास्ति. अत्र हे राम अयं गच्छति इति वदामः चेत् तत्र रामशब्दस्य अन्तिम आकारस्य प्लुतत्वं स्यात् दूरात् हुते. परन्तु अत्र प्लुतत्वं न भवति, यतः अत्र सम्बोधनारूपमेव नास्ति, तथा दूरात् आह्वानमपि नास्ति. अनन्तरं अजो धावति सुहृत् इत्यत्र कथं प्लुतविधानम्? अत्र सुहृत् इति सम्बोधनारूपं. ये सुहृत् अजः धावति इति वयं वदामः दूरात्. अतः सुहृत् इत्यस्य वाक्यस्य टेः प्लुतः इत्यनेन तत्र टी संज्ञकस्य अद् इत्यत्र विद्यमानस्य अकारस्य प्लुतत्वं भवति, अतः सुहृद् इति भवति. अजो धावति सुहृद् इति वास्तवं वाक्यम्. अग्रे सप्तमः प्रश्नः, भक्तयोर्भक्त्यभिन्ने इत्यत्र सन्धिदोषं शोधयतु. अत्र सन्धिविग्रहं कुर्मः चेत् भक्तयोः भक्ति अभिन्ने, अत्र द्वौ भक्तौ स्तः, तयोः द्वयोः अपि भक्तिः भिन्ना, अतः भक्ति
इति द्विवचनरूपं द्विवचनप्रयोगः भक्ति अभिन्ने इति पुनः तत्र विशेषणम् अभिन्ने इति अत्र पश्यामः चेत् सन्धियुक्तवाक्ये भक्तयोः तत्र विसर्गस्य रेफः ततः परं भक्त्यभिन्ने तत्र यणादेशसन्धिः इको एनचि इत्यनेन तथा कृतं वर्तते परन्तु ईदुदे द्विवचनं प्रगृह्यम् इत्यनेन भक्ति इत्यस्य प्रगृह्यसंज्ञा भवति प्लुतप्रगृह्याचिनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति अतः तत्र सन्धिः न करणीयः अतः सः एव अत्र दोषः अत्र एतादृशं भक्त्यभिन्ने एतादृशं रूपं तु असाधुरूपम् अनन्तरम् अष्टमः प्रश्नः अदसो मात् इत्यत्र मात् किमर्थम् अत्र क्षम्यतां द बाटम् स्ट्रोक् इस् मिस्सिङ्ग् अत्र मात् किमर्थम् इति चेत् अत्र अमुक इत्थम् इत्यर्थम् अत्र अमुके इति एकं रूपम् अमुके इत्थम् इत्यत्र सन्धिः भवति इति सूचयितुं तत्र अदसो मात् इत्यत्र मात् ग्रहणम् इति तत्र उत्तरम् अत्र किमपि उदाहरणं दातुं शक्नुवन्ति अमुके प्लस् एनी अजादि पदं तत्र भवितुम् अर्हति अत्र अमुके अत्र इस् एक्साम्पल् गिवन् इन् अवर् लघु सिद्धान्त कौमुदी बट् यू कैन् गिव् एनिथिङ्ग् विच् स्टार्ट्स् वित् अच् अनन्तरम् ओत् सूत्रेण विहितस्य प्रकृतिभावस्य उदाहरणं लिखत अत्र अहो ईशाः इट्स् अ डैरेक्ट् क्वश्चन् फ्रम् लघु सिद्धान्त कौमुदी नेक्स्ट् वन् धेनो प्लस् इति इत्यत्र प्रकृतिभावः भवति वा विकल्पेन भवति अतः तदेव उत्तरं विकल्पेन भवति इति नदी अत्र इत्यत्र प्रकृतिभावः न भवति आम् अथवा न प्रकृतिभावः न भवति इति वक्तुं न शक्नुमः यतः तत्र प्रकृतिभावः विकल्पेन भवति इको सवर्णे दीर्घस्य इति इको सवर्णे ह्रस्वश्च इति सूत्रमस्ति तेन तत्र प्रकृतिभावः विकल्पेन भवति तेन तत्र नदी अत्र अथवा नद्यत्र एवं रूपद्वयं भवति ह्रस्वे कृते नदी अत्र इति प्रकृतिभावः ह्रस्वे अकृते च तत्र इको एनचि इत्यनेन तत्र एनादेशः पुनः सुधि उपास्यः इत्यत्र इको सवर्णे शाकल्यस्य ह्रस्वश्च एतद् इको सवर्णस्य शाकल्यस्य ह्रस्वश्च इत्यनेन प्रकृतिभावः कथं न भवति अत्र सुध्युपास्यः इत्यत्र एकमेव रूपं भवति सुध्युपास्यः इति यनादेशकृतरूपमेव भवति तत्र विकल्पेन इको सवर्णे शाकल्यस्य ह्रस्वश्च इत्यनेन प्रकृतिभावः न भवति किमर्थम् इति चेत् तत्र न समासे इति एकं वार्तिकं वर्तते तेन अत्र समासः वर्तते अत्र सुधि उपास्यः इत्यत्र समासः अतः तत्र प्रकृतिभावः न भवति हरि ओम् नमस्ते महोदय नमस्ते अत्र विकल्पेन भवति इति अस्ति खलु 11th आम् आम् नदी प्लस् अत्र अत्र आं लिखितं मया विकल्पेन भवति खलु परन्तु भवान् न लिखितं तदनन्तरं विकल्पेन भवति अपि लिखितं न प्रश्नः प्रकृतिभावः न भवति वा आम् न भवति एकनिमिषं विकल्पेन भवति खलु विकल्पेन भवति आम् इति लेखनीयं क्षम्यताम् आम् आम् प्लस् विकल्पेन भवति लेखनीयं मया तत्र दोषः लिखितः अस्तु अहं परिवर्तयामि अग्रे क्षम्यताम् अग्रे किमपि अस्ति वा प्रष्टव्यं न एकनिमिषम् अत्र प्रकृतिभावः न भवति वा इति प्रश्नः अत्र नदी अत्र इत्यत्र प्रकृतिभावः भवति आम् न इति वदामः चेत् आम् भवति विकल्पेन इति वदामः परन्तु अत्र प्रश्ने न अस्ति इति कारणेन मया अत्र उत्तरे अपि न दत्तम् So is it clear now? It's already question as no, so I am just negating that no is not applicable. So the prakriti bhava will happen. So this na is for to negate this na, and then vikalpena bhavati iti uttaram. Astu.
अग्रिमं प्रश्नं गच्छामः. तत्र पठ्यते अत्र द्वित्वस्य प्रसङ्गः अस्ति वा? आम् अस्ति. अनचि च इत्यनेन तत्र पठ्यते इति रूपं भवति. अनन्तरं चतुर्दशः प्रश्नः. चतुर्षु इत्यत्र द्वित्वे कृते किं रूपम्? द्वित्वं न भवति, यतः तत्र शरोचि इत्यनेन निषेधः. अनन्तरं पञ्चदशः प्रश्नः. किं वो अधीतं सन्धिं कृते? तत्र किमु अधीतं तत् अथवा किं वा अधीतम्? अत्र मयो उयो वो वा इति सूत्रं, तेन तत्र विकल्पेन तत्र वकारादेशः भवति. वकारादेशे कृते किं वा अधीतम् इति रूपम्. अकृते किं वो अधीतम् इति भवति. पुनः एकाचित्यनेन तत्र प्रगृह्यसंज्ञा भवति, अतः तत्र प्रकृतिभावः भवति. किमु अधीतं तत्र सन्धिः न करणीयः. अनन्तरं षोडशः प्रश्नः. इन्द्रे च इत्यत्र च इत्यस्य आवश्यकता का अस्ति? अत्र च इत्यनेन तत्र अवङ् इत्यस्य अनुवृत्तिः भवति इति ज्ञायते. तेन गवेन्द्रः इत्यत्र अवङ्गादेशः भवति. अनन्तरं सप्तदशः प्रश्नः. अच् प्रकरणे प्रकृतिभावविधायकानि सूत्राणि लिखत. I think from 16 onwards is the second section, I guess. Yeah, from 16 onwards, this is the second section. It's optional questions there are. Okay, Indre cha ityatra cha iti avashyakata avang videsharth avang adesha vidhanartham iti uttaram. Anantaram saptadashah prashnah. Ach prakarane prakriti bhava vidayakani sutrani likhata. अत्र षट् सूत्राणि सन्ति. प्रायशः गोसूत्रात् आरभ्य भवति. गो विभाषा इत्यस्मात् आरभ्य षट् सूत्राणि अस्माकं लघुसिद्धान्तकौमुद्याः भवन्ति. अनन्तरम् अष्टादशः प्रश्नः. अत्र त्रिपाद्यां प्लुतविधाने सति प्लुतप्रगृह्याचिनित्यम् इत्यत्र सपासप्ताध्यायां कथं सिद्धम्? भवन्तः अवगतवन्तः वा इति न जानामि. अत्र किम् उच्यते? धूराधूते च इत्येतत् सूत्रं प्लुतविधानार्थं भवति. तेन सूत्रेण तेः प्लुतत्वं भवति. अतः एव हे रामा इति रूपम्. अत्र रामा इति प्लुतविधानं तु धूराधूते इति सूत्रेण भवति. तत् सूत्रं त्रिपाद्याम् अस्ति. इदानीं प्लुतप्रगृह्याचिनित्यम् इत्यनेन विधीयमानः प्रकृतिभावः सपादसप्ताध्यायम् अस्ति. अतः सपादसप्ताध्यायं यत् सूत्रं प्लुतप्रगृह्याचिन्त्यम् इति अस्ति, तत्र प्लुतविधानं नैव भवति कुत्रापि. अत्र प्लुतविधानं त्रिपाद्यामेव भवति. अतः तत्र असिद्धत्वं नास्ति इति न स्वीकरणीयं. तत्र सिद्धत्वं भवति. अतः यद्यपि तत्र दूराधूते इत्येतत् सूत्रं त्रिपाद्याम् अस्ति, परन्तु तत् सूत्रं प्लुतप्रगृह्याचिनित्यम् इत्येतस्मात् पूर्वमस्ति इत्येव अस्माभिः मन्तव्यम्. अतः कश्चन शास्त्रीयविषयः अयम्. अतः अत्र त्रिपाद्यां प्लुतविधाने सति प्लुतप्रगृह्याचिनित्यम् इत्यत्र सपादसप्ताध्याय्यां कथं सिद्धम् इति चेत् आश्रयात् सिद्धम् इति उत्तरं तत्र. अनन्तरं नवदशः प्रश्नः. दूराधूते च इत्यत्र टेः इत्यस्य अनुवृत्तिः किमर्थम्? तत्र टेः यदि न भवति, प्रायशः अन्तिम अच्वर्णस्य एव प्लुतत्वं भवति. अतः टे इति अस्ति कारणेन अन्तिम अच्वर्णस्य भवति. अर्थात् अन्तिम अजन्तानामेव प्लुतत्वं स्यात्. यदि टेः इति न भविष्यत् तर्हि अजन्तामेव प्लुतत्वं स्यात्. अत्र टेः अस्ति इति कारणेन हलन्तामपि प्लुतत्वं भवति. अतः सुहृत् इति तत्र प्लुतत्वं भवति. अतः तत्र टेः प्लुतत्वं कृतम्. अनन्तरम् अन्तिमः प्रश्नः. आङ्गः कति अर्थाः भवन्ति? उदाहरणानि कानि? अत्र त्रयः अर्थाः. अत्र पञ्च अर्थाः न सन्ति. आङ् इति नकारयुक्तमस्ति. तत्र त्रयः अर्थाः. तत्र ईषदर्थे, मर्यादार्थे, अभिविद्यर्थे एवं त्रयः अर्थाः
यदि उदाहरणानि अपि लिख्यन्ते साधु भवति। अस्तु, अत्र प्रश्नाः सन्ति वा? अस्तु, प्रश्नाः न सन्ति। तर्हि वयं समापयामः। If possible, please send your marks, your self-corrected marks in the comment section of the video, or maybe you can drop in the Telegram group. अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।